मात्राशीती अध्याय. मात्राशी स्यात् आहार मात्रा पुनरग्निबलापेक्षिणी. यावद्हि अस्य अशनमशितम् अनुपहत्य प्रकृतिं यथा कालं जरां गच्छति तावदस्य मात्रा प्रमाणं वेदितव्यं भवति. द्रव्यापेक्षया च त्रिभागसंहित्यम् अर्धसंहित्यं वा गुरुणाम् उपदिश्यते. लघूनामपि च नातिसंहित्यम् अग्नेर्युक्त्यर्थम्. मात्रावधि अशनमशितम् अनुपहत्य प्रकृतिं बलवर्ण सुख आयुषा योजयति उपयुक्तारम् अवश्यमिति. वल्लूरं शुष्कशाकानि शालूकानि बिसानि च नाभ्यसेत् गौरवान् मांसं कृशं नैवोपयोजयेत्. कुर्चिकांश्च किलाटांश्च शौकरं गव्यमाहिषे मत्स्यान् दधी च माशांश्च यवकांश्च न शीलयेत्. षष्ठिकांशालिमुद्गांश्च सैन्धवामलकेयवान् अन्तरिक्षं पयस्सर्पिर्जाङ्गलं मधुचाभ्यसेत्. तच्च नित्यं प्रयुञ्जीत स्वास्थ्यं येनानुवर्तते. अजातानां विकाराणाम् अनुत्पत्तिकरं च यत् सौवीरमञ्जनं नित्यं हितमक्ष्णोः प्रयोजयेत्. पञ्चरात्रेऽष्टरात्रे वा श्रावणार्थे रसाञ्जनं चक्षुस्तेजोमयं तस्य विशेषाश्लेष्मतोभयम्. ततः श्लेष्महरं कर्म हितं दृष्टेः प्रसादनम्. प्रयोगपाने तस्याष्टौ कालाः सम्परिकीर्तितः. वातश्लेष्मसमुत्क्लेशः कालेष्वेषु हि लक्ष्यते. स्नात्वा भुक्त्वा समुल्लिख्य क्षुत्वा दन्तान् निघृष्य च नावनाञ्जननिद्रान्ते चात्मवान् धूमपो भवेत्. तथा वातकफात्मानो न भवन्त्यूर्ध्वजत्रुजः. वर्षे वर्षे अणुतैलं च कालेषु त्रिषु नाचरेत्. प्रावृट्शरद्वसन्तेषु गतमेघेन भस्थले. नस्य कर्म यथा कालं यो यथोक्तं निषेवते. दद्यादेषु अणुतैलस्य नावनीयस्य संविधिः. अस्य मात्रां प्रयुञ्जीत तैलस्यार्धफलोन्मितां. स्निग्धस्विन्नोत्तमाङ्गस्य पिचुना नावनैस्त्रिभिः. त्र्यहात्र्यहाच्च सप्ताहम् एतत् कर्म समाचरेत्. निवातोष्णसमाचारी हिताशी नियतेन्द्रियः. तैलमेतत् त्रिदोषघ्नम् इन्द्रियाणां बलप्रदम्. नित्यं स्नेहार्द्रशिरसः शिरःशूलं न जायते. न खालित्यं न पालित्यं न केशाः प्रपतन्ति च. बलं शिरः कपालानां विशेषेणाभिवर्धते. दृढमूलाश्च दीर्घाश्च कृष्णाः केशा भवन्ति च. इन्द्रियाणि प्रसीदन्ति सूतक् भवति चाननम्. निद्रालाभः सुखं च स्यान् मूर्ध्नि तैलनिषेवणात्. नगरी नगरस्येव रथस्येव रथी यथा. स्वशरीरस्य मेधावी कृतेषु अवहितो भवेत्.